सर्वजनानां क्षेमस्थैर्य विजयवीर्य अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काम्यमोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं राजद्वारे सर्वकार्य अनुकूलता सिद्ध्यर्थं मनोवांछता फलसिद्ध्यर्थं आरोग्य दृढ़गात्र वज्रशरीराभिवृद्ध्यर्थं लोकक्षेमार्थं श्री पद्मावती श्रीनिवास कृपाकटाक्ष सिद्ध्यर्थं कल्याण महोत्सवम् आचार्य मुखेन अद्य करिष्ये सर्वं श्री लक्ष्मी वेंकटेशार्पणमस्तु गोविंदा।
विश्व आजवः सरस्वतीः ऋभिः संभृतो रसः ब्राह्मणेष्वमृतको हितं पावमानेत्य सन्तु नः इमं लोकमथो अमं कामान् समर्थयन्तु नः देवीर्देवैः समावृताः पावमाने स्वस्तिगणीः सुजघाभिघृतच्युतः ऋषभिः संभृतो रसः ब्राह्मणेष्वमृतको हितं येन देवा पवित्रेण आत्मानं वन्दे सदा तेन सहस्रधारेण पावमान्यः पुनन्दु मा प्राजापत्यं पवित्रम् अरोग्यामकं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्मपुरीमहे इन्द्रस्तुतीति सह मा पुनातो सोमस्तुत्या वरुणः समीत्या यमो राजा प्रभृणाभिः पुनातु मा यादवेदामोच्चयन्त्या पुनातो भूर्भुवः स्वः तत्संयोरावृणीमहे रात्रियज्ञाय रात्रियज्ञपतये दैवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं तन्नो अस्तुतिपदे संयतपदे ॐ शान्ति शान्ति शान्तिः सखेदं पश्य विधर्तरिदं पश्य नागेदं पश्य यमधिष्ठा श्रुतं वरिष्ठम् अमृताजान्याहुः सूर्यो वरिष्ठो अक्षभिर्विभाति अनुद्या वा पृथिवी देवपुत्रे दीक्षाधितपसो योनिः तपोसि ब्रह्मणो योनिः ब्रह्मासि क्षत्रस्य योनिः क्षत्रमश्रितस्य योनिः तमसि भूरारभे श्रद्धां मनसा दीक्षां तपसा विश्वस्य भुवनस्याधिपत्नीं सर्वे कामा यजमानस्य सन्तु पातं प्राणं मनसान्वारभामहे प्रजापतियो भुवनस्य गोपाः तनो मृत्योस्वागतां पात्रकोहसः योग्यवाजनामसीमहि इन्द्रसाक्वरकागत्रीं प्रपद्ये शान्ते गणस्मि इन्द्रसाक्वरतृष्टुभं प्रपद्ये शान्ते गणस्मि इन्द्रसाक्वरजगतीं प्रपद्ये शान्ते गणस्मि इन्द्रसाक्वरानुष्टुभं प्रपद्ये शान्ते गणस्मि इन्द्रसाक्वरपङ्क्तिं प्रपद्ये शान्ते गणस्मि आहं दीक्षामर्हमृतस्य पत्नीं गायत्रेण छन्दसा ब्रह्मणा च सुजको सत्येधाजी सत्यमृतेधाजी कृतञ्च मे सत्यञ्च भूतां ज्योतिरभूवको सुवरगमं सुवर्कल्लोकन्नागस्य पृष्ठं बृध्नस्य विष्टपमगमं पृथिवी दीक्षा प्रजातिर्दीक्षजा दीक्षितः वाजुर्दीक्षजा दीक्षितः यया वाजुर्दीक्षजा दीक्षितः यया त्वा दीक्षजा दीक्षजामि द्यौर्दीक्षा ययादित्यो दीक्षजा दीक्षितः ययादित्यो दीक्षजा दीक्षितः यया त्वा दीक्षजा दीक्षजामि दिशो दीक्षा यया चन्द्रमा दीक्षजा दीक्षितः यया चन्द्रमा दीक्षजा दीक्षितः यया त्वा दीक्षजा दीक्षजामि आपो दीक्षा यया वरुणो राजा दीक्षजा दीक्षितः यया वरुणो राजा दीक्षजा दीक्षितः यया त्वा दीक्षजा दीक्षजामि वोषसजो दीक्षा यया सोमो राजा दीक्षजा दीक्षितः यया सोमो राजा दीक्षजा दीक्षितः यया त्वा दीक्षजा दीक्षजामि वाग्दीक्षा यया प्राणो चन्द्रमा दीक्षजः यया प्राणो दीक्षजा दीक्षितः यया त्वा दीक्षजा दीक्षजामि
पृथिवी त्वादीक्षमानमनुदीक्षताम् अन्तरिक्षं त्वादीक्षमानमनुदीक्षताम् द्यौस्त्वादीक्षमानमनुदीक्षताम् दिशस्त्वादीक्षमानमनुदीक्षन्ताम् आपस्त्वादीक्षमानमनुदीक्षन्ताम् ओषधयस्त्वादीक्षमानमनुदीक्षन्ताम् स्वादीक्षमानमनुदीक्षताम् ऋचस्त्वादीक्षमानमनुदीक्षन्ताम् सामानित्वादीक्षमानमनुदीक्षन्ताम् यजोगं शित्वादीक्षमानमनुदीक्षन्ताम् आश्चरात्तिश्च ऋषिश्च विष्टिश्च ऋषिश्चापतिश्च आपश्चौषधयश्च ऊर्जसूमृता च तास्त्वादीक्षमानमनुदीक्षन्ताम् स्वेदक्षेदक्ष पितेहसीत देवानागौ सुम्नो महतेर्नाजा स्वादच्छत्मनुवासं विजस्व पिते वैधिसूनवा सुसेवः शिवो मा शिवमाविशा सत्यं म आत्मा श्रद्धा मे क्षितिः तपो मे प्रतिष्ठा सुविदत्मसूतामादिशो दीक्षयन्तु सत्यमस्मि अहन्वदस्यमदचित्तमेतत् ममासि योनिर्तवयोनिरस्मि ममैव संवह हौजान्यग्ने पुत्रपित्रे लोकविद्यातवेदः आजुक्वानः सुप्रतीकपुरस्तात् अग्ने स्वाञ्योनिमासीत साध्या अस्मिन् तथे अध्युत्तरस्मिन् विश्वे देवागजमानस्य सीदता एकमिषे विष्णुस्त्वान्वेतु देवोर्जे विष्णुस्त्वान्वेतु त्रीणि व्रताज विष्णुस्त्वान्वेतु चत्वारि माजो भवाज विष्णुस्त्वान्वेतु पञ्चवसुभ्यो विष्णुस्त्वान्वेतु षड्राजस्कोषाज विष्णुस्त्वान्वेतु सप्तसप्तभ्यो होत्राभ्यो विष्णुस्त्वान्वेतु सखाय सप्तपदा अभूमा दक्ष्यन्ते गमेजम् सख्यात्ते माजोषं सख्यान्मे माजो अष्टाः सासि सुब्रह्मण्ये तस्याहस्ते पृथिवीपादः सासि सुब्रह्मण्ये तस्यास्तेऽन्तरिक्षं पादः सासि सुब्रह्मण्ये तस्यास्ते द्यौः पादः सासि सुब्रह्मण्ये तस्यास्ते दिसप्पादः परोरजास्ते पञ्चमः पादः सा न एषामोऽर्जुं धुक्ष्वा तेजगिन्द्रजं ब्रह्मवत्समन्नाद्यं इमे त्वापयस्पतिं देवानान्धेन गोसुदुघामनपस्फुरन्तीम् इन्द्रसोमं पिबतु क्षेमो अस्तु नः इमान्नराः कृणुत वेदिमेत्य वसुमतीको रुद्रवतीमादित्यवतीं वर्तन्ति वः नाभापृथुजाः यथा जङ्गजमानो नरिष्येत् देवस्य सवितुः सवे चतुष्खण्डा युवतिष्वेषाः धृतप्रतीका भुवनस्य मध्ये तस्याग्ं सुवर्णावधियो निविष्टौ तयोर्देवानामधिभागधेयम् अपजन्यं भगिन्नुता अपचक्राय वर्तजा गृहगो सोमस्य गच्छतम् अवावुवेतन्दिगसे निरिष्यसि देवागुं यदेशि पथिभिः स्मृतेभिः यत्र गन्ति सुकृतो नापि दुष्कृतः तत्र देवस्य पिता दधातु यदस्य पारेर्जसः शुक्रं ज्योतिरजागता तन्नः परिषदति द्विषः अग्ने वैश्वानरस्याः यस्माद्भीषावासिष्ठाः ततो न अभयं दुःखी प्रजाभ्यस्तुर्वाभ्यो मृडा नमो रुद्राय मेषुषे यस्माद्भीषाण्यशतः ततो न अभयं दुःखी प्रजाभ्यस्तुर्वाभ्यो मृडा नमो रुद्राय मेषुषे उदुस्वदिक्षप्रतिदिक्षमारिषः नेमं यज्ञं गजमानं च रीरिषः सुवर्गे लोके गजमानकं हि देहि मान्नागस्य विष्ठे परमे व्योमन् अदुष्यखण्डायुवतुस्य वेषाः धृतप्रतीका वयुनानि वस्ते शास्त्रेत्यमाना महते दोभगाजा सामेधिक्य गजमानाय कामान् शिवाच मे चक्माकीभिः शोनाच मे झुटताकीभिः ऊर्जस्वतीक मे पजस्पतीकैभिः विषमोर्जं मे बिन्वस्वा
ब्रह्मतेजो मे बिन्वस्व क्षत्रमोजो मे बिन्वस्व आयुर्नाट्यं मे बिन्वस्व प्रजां वसून् मे बिन्वस्व अस्मिन् यज्ञ उपभूय इन्नु मे अविक्षोभाय परिधिं दधामि धत्ताधरुणोधरीजान् अग्निर्दोषागुं श्रीनिगतोऽनुजाति विच्छिदग्निविधृतिभ्यागुं सपत्नान् जातान् भ्रातृजान् केतुजनिष्यमानाः विशो इन्द्राभ्यां विधमां येनान् अहद्दस्नानामुत्तमोऽसानि देवाः विश्वगन्धेन दमाने अदातिं विश्वं पाप्मानममतिं दुर्मरायुं चैतन्ति देवी सुकृतस्तु लोके धृति स्वविधृति स्तुधृति प्राणान्मगिधारिगतं प्रजान्मगिधारिगतं वसून्मगिधारिगतम् अयं प्रस्तरबुधकश्च धर्ता धर्ताप्यगाजानामुतानो जाजानाः तदाधारसमिधा विश्वरूपाः तस्मिन् सुच अध्यासादगामि आरोहमथो जुहुदेवजानान् यत्परिषगप्रथमजाये पुराणाः हिरण्यपक्षाजिरासम्भृताङ्गा महाशिमा सुपुत्राङ्गत्र लोकाः अवाहं बाध उपभृत सपत्नान् जातान् भ्रातृजान् एति जनिष्यमानाः दोहै यज्ञको सुजखामि वधेनो अहमुत्तरो भोजासम् अधरे मत्सपत्नाः यो मा वाचा मनसा दुर्मरायुः रुदारातीयातभिदासदग्ने इदमस्य चित्तमथनं ध्रुवाजाः अहमुत्तरो भोजासम् अधरे मत्सपत्नाः ब्रह्मा गुरुश्चन्द्रदेवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः गुरवे सर्वलोकानां नटवे भवरत्नन्ते सर्वविद्यानां दक्षिणामूर्तये नमः अज्ञानतिमिरान्धस्य ज्ञानाञ्जलादयदक्षरण्येन दम्येन तस्मै श्रीगुरवे नमः श्रीकन्वदत्यानाथमहर्षिभ्यो नमः श्रीयाज्ञवल्क्यपरब्रह्मणे नमः श्रीरुद्रे नारायणस्वामिने नमः अनेकोटिप्रदक्षिणनमस्कारान् समर्पयामि मये गृह्णाम्यग्रे अग्न्यङ्गराजस्पोषाय सुप्रजास्त्वय सुवीर्याय मामो देवताः सचन्ताम् अपां पृष्ठमासयोनिरग्न्याः समुद्रमितः पिन्वामानं वर्धमानो महातपुष्करे दिवो मात्राजावरिम्ना प्रतस्व ब्रह्मा जज्ञानं प्रथमं पुरस्ताद्विषये मतःसृजो वेन आवह सपुज्न्या उपमास्य विष्ठाः सतश्चयो निमसतश्च विवाह हिरण्यगर्भः समापत्तताग्रे भूतस्य जातप्रतिरेक आसीत् तदा आधारपृथिवीद्यामुते मान् तस्मै देवाय अभिजाविधेमान् द्रप्तश्च स्कन्दपृथिवीमनुद्याविमञ्चयो निमनयश्च पूर्वाः समानयो निमनसञ्चरन् द्रप्सञ्जोहोम्यनो सप्तहोत्राः नमोऽस्तु सप्तेभ्यो ये के च पृथिवीमनो अन्तरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः या ईशावो जातुधानानां ये वा वनस्पतिर्गिरणो ये वा आवटेडुसेरतेभ्यः सर्पेभ्यो नमः ये वा मेरोचने दिवो ये वा सूर्यस्तरश्मिषो येषामप्सु सदस्कतं तेभ्यः सर्पेभ्यो नमः कृणश्व वाजप्रदेतन्नवृत्ते याहिराजे मा वायुभेन दृश्ये मनप्रसेतिम्रोणानोस्थातिविद्यारक्षदत्तपिष्टैः तव भ्रमास आशुयापादन्तनष्पददृशतासोषोजानः तपोऽग्रश्यज्ञजक्वा आपतङ्गानसन्दितो विसृज विश्वाकुल्काः प्रतिस्पशो विसृजतोर्णेतमोपवापाजुर्विशो अस्य अदभ्यः यो नो दूरे अगसग्गसो यो अन्त्यग्नेमाकृष्टे व्यधिरदर्शेत्
उदग्नेदट्टप्रत्यातानश्वान्यमित्रा ओषधास्तिग्महेते यो नो अरातिग्गसमिधानचक्रनीता सन्धक्षदसन्नदुष्कम् ऊर्ध्वभावप्रतिविद्याध्यस्मताविष्कणस्वदैव्यान्यग्ने अवस्थिरतानुहयातजोनां जामिमजामिं प्रमृणेः शत्रून् अग्नेष्ट्वातेजतादयामि अग्निर्मोर्धातिपक्कपतिपृथिव्या अयम् अपाङ्गरेता अग्गसिजन्वति इन्द्रः सत्तौ जातादयामि भुवो यज्ञश्चरजातश्च नेता यत्र आनयद्भिश्चता ते शिवाभिः दिविमूर्धानं ददशस्वरुषां जग्वामग्नेजकृषयं व्यवाहम् अभो अध्यक्षसमिधा जनानां प्रतिधेनुमेवायते मुषासम् जक्वा एव प्रभजामुज्जिगाना प्रभानवशिश्रतेनाकमच्छ नमोऽस्तु सर्पेभ्यो ये के च पृथिवी मनो ये अन्तरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः या ईशावो जातु दानानां ये वा वनस्पते गिरणो ये वा आवटेषुसेरतेभ्यः सर्पेभ्यो नमः ये वा मीरोचने दिवो ये वा सूर्यस्तरश्मिषु येषां सदस्कृतं तेभ्यः सर्पेभ्यो नमः कृणुष्ववाचप्रतितुन्नपृथ्वी याहि राजे मा वा वायुभेन त्रिष्वेमनुप्रसीतिं द्रोणानोस्थासि विद्या रक्षसस्तपिष्ठैः तव भ्रमास आसुयापातन्तनुष्पतदृशतासोऽसूचानः तपोऽग्रशग्नजग्वा पतङ्गानसन्दितो विसृज विश्वागुल्काः प्रस्पशो विसृजतोर्णे तमो भवापायुर्विशो अस्यादब्धः यो नो दूरे अगसग्गसो यो अन्तग्नेमाकिष्ठे व्यतिरातदर्शेत उदग्नेदट्टप्रत्यातानश्वान्नमित्रा ओषधात्तिग्महेत यो नो अरातिग्गसमिधानचक्रे नीता सन्दक्षदसन्नदुष्कम् ऊर्ध्वो भावप्रतिविद्याद्यस्मताविष्कोणस्त्वदैव्या अन्यग्ने अवस्थिरतानुहयातजोनां जामिमजामिं प्रमृणेः शत्रून् अग्नेष्ट्वातेजसादयामि अग्निर्मोद्धातिपक्कपतिपृथिव्या अयम् अपाङ्गरेता अग्गसिजन्वते इन्द्रः सत्तौ जातसादयामि भुवो यज्ञश्चरजातश्च नेता यत्र आनयद्भिश्चते शिवाभिः दिविमूर्धानं ददशस्वरुषां जग्वामग्नेजकृषे अव्यवाहम् ध्रुवासि धरुणास्त्रेता विश्वकर्मणा मात्वा समुद्रवद्वाते अन्मासो पर्णो व्याथमाना पृथिवीन्द्रग्गाः प्रजापादिष्ट्वा सादयत्तपां पृष्ठे सामुद्रयन् अचस्वते प्रदस्तते पृथिव्यासि भूरासि भूमिरस्य देदरति विश्वधाया विश्वस्य भुवानस्य धत्रि पृथिवीं यच्छ पृथिवीन्द्रग्गः पृथिवीं माहिग्गसीः विश्वस्मै प्राणाय अपानाय व्यानाय दानाय प्रतिष्ठाय चरित्राय अग्निष्ट्वापि पातुमक्या स्वस्त्याच्छद्दिषा सन्तामेन तया देवतायाङ्गरस्वध्रुवासीद काण्डात् प्रोहन्ते परोषपरुषस्परि एवानो दूर्वे प्रदानसहस्रेण सतेन च या सतेन प्रतनोषि सहस्रेण विरोहासि तस्यास्ते देवीष्टके विधेम हविषा वयम् यास्ते अग्निसूर्यर्चो दिवा तन्वन्तिरश्मिभिः ताभिर्नो अद्य सर्वाभिरुचे जनायनस्कृधि यावो देवाः सूर्यर्चो गोस्वस्वेषु यारुचाः इन्द्राग्नेताभिः सर्वाभिरुचन्नो दत्त बृहस्पते विराज्योतिरधारय स्वराज्योतिरधारयते प्रजापादिष्ट्वा साधयत पृष्ठे पृथिव्या ज्योतिष्मतीम् विश्वस्मै प्राणाय अपानाय व्यानाय विश्वं ज्योतिर्यच्छ
द्यावा पृथिवी इमे वासन्ति ऋतु आभिकल्पमाना इन्द्रामिव देवा आभिसंवेशन्तु तया देवतायाङ्गरस्वध्रुवे सेदतम् अशाक्लायतः मानातः स्वाराते सहस्रपृतनायतः सहस्रावीर्याजसामा जिन्वा सहस्वेमा अभिमाते सहस्रपृतनायतः सहस्रसर्वं पाप्मानग्रसः मानास्योषधे मधुवाता आरतायते मधुक्षरन्ति सिन्धावः माध्वेर्नः सन्तोषाधीः मधुनक्त मधोषसो मधुमत्पात्ते वग्रजाः मधुज्जौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमाओ अस्तु सूर्याः माध्वीर्गावो भवन्तु नः अपाङ्गं वंसेदमात्वा सूर्यो पिता अप्सि माग्निर्वैश्वानरः अच्छन्नपत्रा प्रजानुपेक्षत्वा व्याविष्टिश्च दतां क्रेन् समुद्रान् समासृपः स्वर्गानपां पतर्वृषभजिष्ठाकानां पुरीशं वसानः सुगतस्य लोके तत्र गच्छ यत्र पूर्वे परेताः महीद्यौ पृथिवी च न इमं यज्ञं मे मक्षतां विवृतान्नो बरीमभिः विष्णो कर्माणि पश्यत यतो अव्रतानि पस्पसे इन्द्रश्च युज्यश्च खा ध्रुवासि धरुणे तो यज्ञे प्रथममेभ्यो योनिभ्यो अधिजातवेदाः स गायत्र्या तृष्टुभा अनुष्टुभा च देवेभ्यो हव्यं वाहतो प्रजानन् इषे राजे रामस्तु सहसेद्युम्न ऊर्जे अपत्याय सम्भ्रालासिस्वरालासि सारस्वतोत्तोत्सौ प्रावताम् अग्ने यक्ष्वाह्येतवा स्वासो देवसाधवाः अरं वहन्त्यमन्यवे यक्ष्वाहि देवहूतमाौ अश्वाौ अग्नेरतिरिव निहोता पूर्वस्सादः सम्यक् श्रावन्ति सरितो नधेना अन्तर्हृता मनसा पूयमानाः गतश्च धारा अभिजागसेमिरन्नयो वेदसो मध्ये अग्नेः ऋचेत्वा रुचेत्वा भासेत्वा ज्योतिषेत्वा अबोदितं विश्वस्य भुवनस्य वाजेनमग्नेर्वैश्वानरस्य च अग्निर्ज्योतिषा ज्योतिष्मान् रुक्मो वर्चस वर्चस्वान् सहस्रदाजसहस्राजत्वा आदित्यं गर्भं पयसा समन्ति सहस्रश्च पृथिमां विश्वरूपं परे वृन्दिहरसमाभिमग्गस्थाः शतायुषं गृणयक्षीयमानः वातश्च ज्योतिं वरुणस्य नाभिमस्त्वं जज्ञानग्रसारिरस्य मध्ये सुषं नदीनाग्रहरिमद्रे बुग्धमग्ने माहिग्रसे परमे व्योमन् अजस्रमिन्दो मरुषम्भोरण्यमग्निमेले पूर्वचित्यं नमोभिः सपर्वाभिर्ऋतुसक्कल्पमानो गां माहिग्रसेरदितिं विराजम् वरोत्रेयं तुष्टुर्वरोरस्य रामिमभिं जज्ञानग्रराज रजस्ता परस्मात् महेग्रसास्त्रीमसिरस्य मायामग्ने माहिग्रसे परमे व्योमन् यो अग्नेरग्नेरद्यजायतशोकात् पृथिव्या उत वा दिवस्परि येन प्रजा विश्वकर्मा जजानतमग्ने लप्परिते वृणक्तो चित्रं देवानामुदाकादनेकं चक्षुर्मित्रस्य वरोणस्याग्नेः आप्राद्यावा पृथिवी अन्तरिक्षग्सूर्य आत्मा जगतस्तस्तुषश्च इमं माहिग्रसेद्युपादं पशुग्रसहस्राक्षमेधाय चीयमानः मजुं पशुं मेधमग्न्यजुरस्वते राजन्वानस्तन्वो निषेध मजं ते सुकृच्छत यं धिष्णस्तन्ते सुकृच्छत मम माहिग्रसीरेकाथपं पशुं कानिक्रतं वाजिनं वाजिनेषु गौरमारण्यमनो ते दिशामितेन चन्वानस्तन्वो निषेध गौरं ते सुकृच्छत यं धिष्णस्तन्ते सुकृच्छत हिमग्रसाश्रग्रसतधारमुत्सं वित्स्यमानग्रधरस्य मध्ये घृतं दुगानामदेतिं जनायाग्ने माहिग्रसे परमे व्योमन् गभयमारण्यमनो ते दिशामितेन जन्वानस्तन्वो निषेध गभजं ते सुकृच्छत यं धिष्णस्तन्ते सुकृच्छत
इममोर्नायं वरोणस्य नाभ्यन्तशं पशूनां धिपदां चतुष्पदां तष्टप्रजानां प्रथमं जनित्रमग्ने माहिग्गसे परमे व्योमन् उष्ट्रामारण्यमनोते दिशामितेन जन्वानस्तन्वो निषेद उष्ट्रं ते च कृच्छतयं दृष्टस्तन्ते च कृच्छतो अजोह्यग्नेरजानिष्ठशोकाशो आपश्यज्जनितारमग्रे तेन देवा देवतामग्रामायज्ञस्तेन रोहामाय नृपमेध्यासः सरभमारण्यमनोते दिशामितेन जन्वानस्तन्वो निषेद सरभं ते सुकृच्छतयं दृष्टस्तन्ते सुकृच्छतो त्वय्याविष्टदासोनृगब्बाय शृणुते गिराः रक्षातोकमुतत्मना अपान्ते मन्दाधयाम्यपान्तोद्मन् साधयाम्यपान्त्वापत्वं साधयामि अपान्त्वा ज्योतिषितादयाम्यपान्त्वाजने साधयामि अर्णवे त्वा सदा ने साधयामि समुद्रे त्वा सदा ने साधयामि शरीरे त्वा सदा ने साधयामि अपान्त्वाक्षये साधयाम्यपान्त्वा सदेशि साधयामि अपान्त्वा सदा ने साधयाम्यपान्त्वा सदस्थे साधयाम्यपान्त्वा योनौ साधयामि अपान्त्वा पुरेशे साधयाम्यपान्त्वा पतजि साधयामि गायत्रेण त्वाच्छन्दसाधयामि त्रेष्टोपेन त्वाच्छन्दसाधयामि जगतेन त्वाच्छन्दसाधयामि आनुष्टुपेन त्वाच्छन्दसाधयामि पाङ्क्तेन त्वाच्छन्दसाधयामि अयं पुरो भुवत्तस्य प्राणो भो वायनो वसन्तप्राणायनः गायत्री वसन्ति गायत्री गायत्रं गायत्रादुपाग्सरोपाग्सोत्रिवृतो रथन्तरं वसिष्ठऋषिप्रजापादिगृहीतया त्वया अप्राणं गृह्णामि प्रजाभ्यः अयं दक्षिणा विश्वकर्मादस्य मनो वैश्वकर्मणं ग्रीष्मो मानसदृष्टुग्रैष्मे दृष्टुभस्वारग्गस्वरादन्तर्यामो अन्तर्यामात् पञ्चदश पञ्चदशाद्बृगत् भरद्वाजऋषि प्रजापादिगृहीतया त्वया मनो गृह्णामि प्रजाभ्यः अयं पश्चाद्विश्वव्याचाच्च चक्षुर्वैश्वव्यदधं वर्षाच्चाच्चुष्यो जगाते वारिषि जगत्याऋक्साममित्सामा शुक्रः शुक्राः सप्तदश सप्तदशाद्वैरूपम् यमदग्निर्षि प्रजापादिगृहीतया त्वया चक्षुर्गृह्णामि प्रजाभ्यः इदमुत्तराश्च श्रोत्रगसौवं सरस्रौत्यानुष्टुपारति अनुष्टुपा ऐलमैलान्मन्ते मन्त्यनायकविघ्नसयेकविघ्नसाद्वैराजम् विश्वामित्रऋषि प्रजापादिगृहीतया त्वया श्रोत्रं गृह्णामि प्रजाभ्यः इयमुपरि मतिस्तस्यैवाङ्मात्या हेमन्तो वाच्य पङ्क्तिर्हैमन्ते पङ्क्ते निधनावन्निधनावत आग्रयण आग्रयणात्रयणवत्रयदृग्गसोत्रयणवत्रयदृग्गसाभ्याग्गसाक्वररैवते विश्वकर्मऋषि प्रजापादिगृहीतया त्वया वाचं गृह्णामि प्रजाभ्यः लोकं प्रणतास्येन्द्रं विश्वाः ध्रुवक्षेत ध्रुवयो निध्रुवाच ध्रुवं यो निमासेदसाधुज उक्कस्य केतं प्रातमं जोषानाश्विनाद्धुर्योषादयतामि हत्वा कुलायने घृतवाते पुरन्दस्यो नेसेदसदाने पृथिव्याः अभित्वा रुद्रावसावो गणन्ति मा ब्रह्मापेऽपिगसौ भागायास्विनाद्धुर्योषादयतामि हत्वा स्वैर्दक्षैर्दक्षामि ते हसेददेवानाग्सुम्ने बृहतेरणाय पिते वैदिसूनवारुसेवा अश्वासा तन्वासं वेधस्वाश्विनाद्धुर्योषादयतामि हत्वा पृथिव्या पुरेणोच्चप्सो नामतां त्वा विश्वे अभिगृह्णन्तु देवाः स्तोमावृष्टा गतवाते असेत प्रजापादस्मे द्रविनाजाजस्वास्विनाद्धुर्योषादयतामि हत्वा आदित्यास्त्वा पृष्ठे सादयाम्यन्तरिक्षस्य धत्रे विट्टं बाणे सामदेवत्र्यं भुवानानाम् ऊर्मिन्द्रप्स अपामाद विश्वकर्माधर्षेरस्विनाद्धुर्योषादयतामि हत्वा
शुक्रस्तुतिश्चग्रयेष्मारतो अग्रेरन्दस्येषोऽसि कल्पेतां द्यावा पृथिवी कल्पन्तामापवोषादयः कल्पन्तामग्नयः पृथङ्मज्जैष्ट्यायथव्राताः ये अग्नयः समानसोऽन्तराद्यावा पृथिवी जिमे ग्रयेष्मारुतो आभिकल्पमाना इन्द्राभिमदेवाभिसंवेदन्तु तया देवतायाङ्गरस्वध्रुवसे एतताम् सम्भूतं भूतां चित्रः केतुप्रभानाभां सम्भारे ज्योतिष्मातिस्तेजस्वानाथपक्षस्तपन्नभितपन्न शोभमान कल्याणः
లంకె శ్రీ వెంకటేశ్వర నీలో మంగను లంకె శ్రీ వెంకటేశ్వర నీలో మంగను దీవించి అంకెల పాన్పు మీద అమరించరో అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు. यदस्य पादेर्षः शुक्रं ज्योतिरजागता तन्नः प्रवृदति द्विषः अग्ने वैश्वानरः स्वाहा यस्माद्भिषावासिष्ठाः ततो न अभयं पृथि प्रजाभ्यः सर्वाभ्यो मृडा नमो रुद्रागमीषुषे यस्माद्भिषाण्यषदः ततो न अभयं पृथि प्रजाभ्यः सर्वाभ्यो मृडा नमो रुद्रागमीषुषे उदुश्रुतिष्ठप्रतिष्ठमारिषः एवं यज्ञं यजमानं चरीरिषः स्वर्गे लोके यजमानकं हि देहि सन्नजेधिद्विपदेशं चतुष्पदे यस्माद्भिषावे पिष्ठा रुद्रागमीषुषे इदमकः तस्मै नमः तस्मै स्वाहा नवावुवेदं विजसे आसानां त्वा विश्वा आसाः यज्ञस्याहेस्थविद्विजौ इन्द्राः चेतनस्य च हुतस्य दृप्यतम् अहुतस्य हुतस्य च हुतस्य च हुतस्य च अहुतस्य हुतस्य च इन्द्रा अग्ने अस्य सोमस्य वेदं पिबतं जुषेथां मागजमानं तमो विदत्
वर्तिशोमो इमा प्रजाः मायस्वाममिमं पिबात् जगं श्रेष्ठामुभयं कृतां पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः तत्त्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः तस्यामेव प्रतिष्ठति राजनाय विद्महे वासुदेवाय धीमहि तन्नो महादेवतेन विद्महे विष्णुपत्नीं धीमहि तन्नो प्रचोदयात् स्वाहा। ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నె నీ రాశి కూటమి గలిగిన రాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నె నీ రాశి కూటమి గలిగిన రాశి కుంభముల కొమ్మకును కుంభరాశి చెలగు హరి మధ్యకును సింహరాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నె నీ రాశి కూటమి గలిగిన రాశి చిన్ని మకరాంతపు పై ఎద చేడకు మకర రాశి కన్నె పాయపు సతికి కన్నె రాశి చిన్ని మకరాంతపు పై ఎద చేడకు మకర రాశి కన్నె పాయపు సతికి కన్నె రాశి వన్నెమై పైడి తుల దూగు వనితకు తులారాశి తిన్నని వాడి గోళ్ళ సతికి వృశ్చక రాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నె నీ రాశి